गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमम् ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमो ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनो श्रीमहागणाधिपतिदेवताभ्यो नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनेवती धेनामवित्र्यवधू श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः वसुवो वदन्ति सा नो मन्त्रेशमूर्जन्तः नाधेनुर्वागस्मान्नुपशिष्टुदयितो अयं मुहूर्तस्तु मुहूर्तोऽस्तु। अस्मिन् मुहूर्तकाले सूर्यादीनां लवानां ग्रहाणामत्यन्तानुकूल्यता शुभफलाव्याप्तिरस्तु। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलाः तयोः संस्मरणात् पुंसां सर्वदा जयमङ्गलः। शुक्लाम्बरधरं विष्णुः शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नो सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे घरेकं स्मरामि यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवाणि धर्मधर्ममा स्मृते सकलकल्याणभागिनो यत्र जायते पुरुषस्तमजं नित्यं प्रजां शरणं मह्यं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्। येषां मृदुश्च भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः। येषामिन्देवरस्यामो हृदयस्थोऽभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः। लक्ष्मीनारायणाभ्यां नमः। महेश्वराभ्यां नमः। वाणीर्नगर्भाभ्यां नमः। श्रीपुरन्दराभ्यां नमः। अरुन्धती वशिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो स्वाहा। ओम माधवाय स्वाहा। पुनः हस्तो वृक्षाय आजम्या ओम केशवाय नमः। ओम आजम्या ओम केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। पुनः हस्तो वृक्षाय చేయగలగాలి। ముందు మగవాళ్ళు చేయగడుక్కొని మీరు తాగండి। కుడి చేయి కడుక్కొని ఎడమ చేత నీళ్ళు వేసుకొని 3 సార్లు తాగాలి। ఆజమ్య ఓం కేశవాయ స్వాహ। केशवाय स्वाहा। ओम नारायणाय स्वाहा। ओम माधवाय स्वाहा। पुनः हस्तो वृक्षाय ओम आजम्य ओम केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। ओम केशवाय स्वाहा। ओम नारायणाय स्वाहा। ओम माधवाय स्वाहा।